ॐ अन्नपूर्णा अन्नदात्री अन्नराशि कृतालया अन्नदा अन्नरूपा च अन्नदान रतोसवा अनन्ता च अनन्ताक्षी अनन्त अच्युता अच्युत प्राणा अच्युतानन्दकारिणी अव्यक्तानन्त महिमा अनन्तस्य कुलेश्वरी अब्धिस्था अब्धि शयना अब्धिजा अब्धिनन्दिनी अब्जस्था अब्जनिलया अब्जजा अब्जभूषणा अब्जभा अब्जहस्ता भा अब्ज च अब्ज पत्रा अनन्तात्मा अग्रिस्था अग्निरूपिणी अग्निजाया अग्निमुखे अग्निकुण्ड कृतालया अकार अग्निमाता च अजयादिति नन्दिनी आद्यादित्य संकाशा आत्मज्ञा आत्मगोचरा आत्मसुरात्मदयिता आधारा आत्मरूपिणी आशा आकाश पद्मस्था अवकाश स्वरूपिणि आशा पुरी अगाधा च अणिमादि सुसेविता अम्बिका बला अम्बा अनाद्या च जयोनिजा अनिशा ईशिका ईशा ईशानी ईश्वर प्रिया ईश्वरी ईश्वरप्राणा ईश्वरानन्ददायिनी इन्द्राणी इन्द्रदयिता इन्द्र सुरिन्द्रपालिनी इन्दिरा इन्द्र भगिनी इन्द्रिया इन्दुभूषिणा इन्दुमाता इन्दुमुखी इन्द्रियाणां वशाङ्करे उमा उमा पतेः प्राणा औड्यानपीठवासिनी उत्तरज्ञा उत्तराख्या हुकारा उत्तरात्मिका रुमाता रू भवारोस्था, रुलृकारस्वरूपिणी ऋकारा च ऋकारा च नृतकप्रीतिदायिनि एका च एकवीरा च एकारैकाररूपिणि ओकारि ओघरूपा च ओघत्रय सुपूजिता ओघस्ता ओघसम्भूता ओघधात्री च ओघसु षोडशस्वरसम्भूता षोडशस्वरूपिणि वर्णात्मा वर्णनिलया शूलिनी वर्णमालिनी कालरात्रिर्महारात्रिर्मोहरात्रिः सुलोचना कालिकपालिनी का कृत्या कालिका सिंह मिनी कात्यायनि कलाधारा कालदैत्य कालदैत्यनिपुन्तनी कामिनि कामवन्द्या च कमनीया विनोदिनी कामकामवनिता कामधूक कमलावते कामदात्री कराली च कामकेली विनोदिनी कामना कामदा काम्या कमला कमलार्चिता काश्मीरलिप्तवक्षोजा काश्मीरद्रवचर्चिता कनका कनकप्राणा कनकाचलवासिनि कनका भा काननस्था कामाख्या कनकप्रदा कामपीठस्थिता नित्या कामधाम निवासिनि कम्बुकण्ठीकरालाक्षि किशोरी च कपालिनी कलाकाष्ठानिमेषा च कालस्था कालरूपिणि कालज्ञा कालमाता च कालधात्री कलावती कालदा कालहाकुल्या कुरुकुल्लाकुलाङ्गना कीर्तिदा कीर्तिहा कीर्तिः कीर्तिस्था कीर्तिवर्धिनी कीर्तिज्ञा कीर्तितपदा कृत्तिका केशवप्रिया केशिवः केलिकारी च केशवानन्दकारिणी कुमुदा भा कुमारी च कर्मदा कमलेक्षणा कौमुदी कुमुदानन्दा कौलिनी च कुमुद्वती कोदण्डधारिणी क्रोधा कूटस्था कूटराश्रया कालकाण्ठीकरालाङ्गी कालाङ्गी कालभूषणा ॐ अन्नपूर्णा अन्नदात्री अन्नराशि कृतालया अन्नदा अन्नरूपा च अन्नदान रतो अनन्ता च अनन्ताक्षी अनन्त अनंता अच्युता अच्युत प्राणा अच्युतानन्दकारिणी अव्यक्तानन्त महिमा अनन्तस्य कुलेश्वरी अब्धिस्था अब्धि शयना अब्धिजा अब्धिनन्दिनी अब्जस्था अब्ज अब्जजा अब्जभूषणा अब्जभा अब्ज भूषणा अब्ज च अब्ज पत्र अनन्तात्मा अग्रिस्था अग्निरूपिणी अग्निजाया अग्निमुखे अग्निकुण्ड कृतालया अकार अग्निमाता च अजयादिति नन्दिनी आद्यादित्यसंकाशा आत्मज्ञ आत्मगोचरा आत्मसुरात्मदयिता आधारा आत्मरूपिणी आशा आकाश पद्मस्था अवकाश स्वरूपिणी आशापुरी अगाधा च अणिमादि सुसेविता अम्बिका बला अम्बा अनाद्या च यो निजा अनिशा ईशिका ईशा ईशानी ईश्वर प्रिया ईश्वरी ईश्वर प्राणा ईश्वरानन्ददायिनी इन्द्राणीन्द्र दयिता इन्द्र सुरिन्द्रपालिनी इन्दिरा इन्द्र भगिनी इन्द्रिया इन्दुभूषिणा इन्दुमाता इन्दुमुखी इन्द्रियाणां वशंकरे उमा उमा पतेः प्राणा औड्यान पीठवासिनी उत्तरज्ञा उत्तराख्या उकारा उत्तरात्मिका रुमाता रू भवारुस्था रूलरुकारस्वरूपिणी ऋकारा च नृकारा च नृतकप्रीतिदायिनि एका च एकवीरा च एकारैकाररूपिणि ओकारि ओघरूपा च ओघत्रय सुपूजिता ओघस्ता ओघसम्भूता ओघधात्री च ओघसु षोडशस्वरसम्भूता षोडशस्वरूपिणि वर्णात्मा वर्णनिलया शूलिनी वर्णमालिनी कालरात्रिर्महारात्रिर्मोहरात्रिः सुलोचना कालिकपालिनी का कृत्या कालिकासी मिनी कात्यायनि कलाधारा कालदैत्य निकुन्तनी कामिनि कामवन्द्या च कमनीया विनोदिनी कामसु कामवनिता कामधूक कमलावते कामदात्री कराली च कामकेली विनोदिनी कामना कामदा काम्या कमला कमलार्चिता काश्मीरलिप्तवक्षोजा काश्मीरद्रवचर्चिता कनका कनकप्राणा कनकाचलवासिनि कनका, कनका, कनका भा काननस्था कामाख्या कनकप्रदा कामपीठस्थिता नित्या कामधामनिवासिनी कम्बुकाण्ठीकरालाक्षि किशोरी का का च कपालिनी कलाकाष्ठानिमेषा च कालस्था कालरूपिणि कालज्ञा कालमाता च कालधात्री कलावती कालदा कालहाकुल्या कुरुकुल्लाकुलाङ्गना <anchoredna> कीर्तिदा कीर्तिहा कीर्तिः कीर्तिस्था कीर्तिवर्धिनी कीर्तिज्ञा कीर्तितपदा कृत्तिका केशवप्रिया केशिहा केलिकारी च केशवानन्दकारिणी कुमुदा भा कुमारी च कर्मदा कमलेक्षणा कौमुदी कुमुदानन्दा कौलिनी च कुमुद्वती कोदण्डधारिणी क्रोधा कूटस्था कोटराश्रया काल करालाङ्गी कालाङ्गी कालभूषणा ॐ <involved> in <language> अन्नपूर्णा अन्नदात्री अन्नराशि कृतालया अन्नदा अन्नरूपा च अन्नदान अनन्ता च अनन्ताक्षी अनन्त अच्युता अच्युतप्राणा प्राणा अच्युतानन्दकारिणी अव्यक्तानन्त महिमा अनन्तस्य कुलेश्वरी अब्धिस्था अब्धि शयना अब्धिजा अब्धि अब्जस्था अब्ज अब्जजा अब्ज अब्जभा अब्जहस्ता च अब्ज पत्राभेक्षणा अनन्तात्मा अग्रिस्था अग्निरूपिणी अग्निजाया अग्निमुखे अग्निकुण्ड कृतालया अकार अग्निमाता च अजयादिति नन्दिनी आद्यादित्यसंकाशा आत्मज्ञा आत्मगोचरा आत्मसुरात्मदयिता आधारा आत्मरूपिणी आशा आकाश पद्मस्था अवकाशस्वरूपिणि आशापुरी अगाधा च अणिमादि सुसेविता अम्बिका बला अम्बा अनाद्या च यो निजा अनिशा ईशिका ईशा ईशानीश्वर प्रिया ईश्वरी ईश्वरप्राणा ईश्वरानन्ददायिनी इन्द्रादयिता इन्द्र सुरिन्द्रपालिनी इंदिरा इन्द्र भगिनी इन्द्रिया इन्दुभूषिणा इन्दुमाता इन्दुमुखी इन्द्रियाणां वशाङ्करे उमा उमा पतेः प्राणा पीठवासिनी उत्तरज्ञा उत्तराख्या उकारा उत्तरात्मिका रुमाता रू भवारुस्था रूलुरुकारस्वरूपिणी ऋकारा च ऋकारा च नृतकप्रीतिदायिनि एका च एकवीरा च एकारैकाररूपिणि ओकारि ओघरूपा च ओघत्रय सुपूजिता ओघस्ता ओघसम्भूता ओघधात्री च ओघसुः षोडशस्वरसम्भूता षोडशस्वरूपिणि वर्णात्मा वर्णनिलया शूलिनि वर्णमालिनी कालरात्रिर्महारात्रिर्मोहरात्रि सुलोचना कालिकपालिनी कृत्या कालिका सिं मिनी कात्यायनि कलाधारा कालदैत्यनिकुन्तनी कामिनि कामवन्द्या च कमनीया विनोदिनी कामसु कामवनिता कामधूक कमलावते कामदात्री कराली च कामकेलि विनोदिनी कामना कामदा काम्या कमला कमलार्चिता काश्मीरलिप्तवक्षोजा काश्मीरद्रवचर्चिता कनकाकनकप्राणा कनकाचलवासिनी कनकाभाकाननस्था भा काननस्था कामाख्या कनकप्रदा कामपीठस्थिता नित्या कामधाम निवासिनि कम्बुकण्ठी करालाक्षी किशोरी च कपालिनी कलाकाष्ठानिमेषा च कालस्था कालरूपिणि कालज्ञा कालमाता च कालधात्री कलावती कालदा कालहाकुल्या कुरुकुल्लाकुलाङ्गना कीर्तिदा कीर्तिहा कीर्तिः कीर्तिस्था कीर्तिवर्धिनी कीर्तिज्ञा कीर्तितप्पदा कृत्तिका केशवप्रिया केशिहा केलिकारी च केशवानन्दकारिणी कुमुदा भा कुमारी च कर्मदा कमलेक्षणा कौमुदी कुमुदानन्दा कौलिनी च कुमुद्वती कोदण्डधारिणी क्रोधा कूटस्था कोटराश्रया कालकण्ठी करालाङ्गी कालाङ्गी कालभूषणा